विजायमानः चन्द्रेरासुक्रवे उन्नयन्ति स्वाधयो मनसादयरेन्द्रः अहङ्कारे साधुधारे समाहनाजे समतिमाराजे सर्वालङ्कारभूषितायै अश्वारूढा महामाराजम्बिकायै नमः दिव्यमङ्गलवस्त्रं समर्पयामि नमः स्वाहा पुष्पावते प्रसूपते फलनीलफलावत अश्वाजवसनित्वरे वीर्धपालकृष्णवः अश्वारूढा महामाराजम्बिकायै नमः पुष्पमालिकां समर्पयामि नमः स्वाहा ओम तामग्निवर्धान्तपदाज्वलन्तीं वैरोधनीं कर्मफले जुष्टां दुर्गां देवीं शरणमहं प्रणत्ये सरसितरसे नमः मधुवाचारताजकुशकन्दिसिन्धवः माद्वीर्णसन्तोषधीः मधुनकमृतोषधिमृतमुद्वाद्यकमृतः मधुज्योतिरपिता मधुमान् गोवनस्पति मधुमागमन्मधुरुक्यः माद्वीर्गावो भवन्तु नः मधु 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 अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा अमृतं भवतु अवस्थात्रयाः एकीकरणं ताम्बूलम् ओम ज्योतिक्षामतिरेशति स्थाहमृतवन्ति सप्तवैशेर्षण्याः प्राणाः प्राणादीक्षा प्राणेरेव प्राणां दीक्षा उपबन्धे पूर्णाहुतिमुत्तमाञ्च भवति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो ह्यं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते साधुकाजे साधुधाजे समाहनाजे सपरिवाराजे सर्वालङ्कारभूषिताये असर्वण ओम अश्वारूढा महाबालाजम्बिकायै नमः गन्धपुष्पाक्षरमुद्गोपदामूलभेदा महापूर्णाहुतिः